नीलसरस्वतीस्तोत्रम्। ॐ अस्य श्रीनीलसरस्वतीस्तोत्रम्। घोररूपे महारावे सर्वशत्रुभयङ्करी, भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम्। ॐ सुरासुरचिते देवी सिद्धगन्धर्वसेविते, जाड्यपापहरे देवी त्राहि मां शरणागतम्। जटाजूटसमायुक्ते लीलाजिह्नान्तकारिणी, द्रुतबुद्धिकरे देवी त्राहि मां शरणागतम्। सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तुते, सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतम्। जडान्ना जडता हन्ति भक्तान्ना भक्तवत्सला, मूढता हर मे देवी त्राहि मां शरणागतम्। वं ह्रूं ह्रूं कामये देवी बलिहोमप्रिये नमः, उग्रतारे नमो नित्यं त्राहि मां शरणागतम्। बुद्धि देहि यशो देहि कवित्वं देहि देहि मे, मूढत्वं च हरे देवी त्राहि मां शरणागतम्। इन्द्रादिविलसद्द्वन्द्ववन्दिते करुणामयी, तारे ताराधिनाथास्ते त्राहि मां शरणागतम्। अष्टम्या च चतुर्दश्यां नवम्या यः पठेन्नरः, षण्मासे सिद्धिमाप्नोति नात्र कार्या विचारणा। मोक्षार्थी लभते मोक्षं धनार्थी लभते धनम्, विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम्। इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्तिः, तस्य शत्रुः क्षयं याति महाप्रज्ञा प्रजायते। पीडिया वापि सङ्ग्रामे जाड्ये दाने तथा भये, यम् इदं पठति स्तोत्रं शुभं तस्य न संशयः। इति प्रणम्य स्तुत्वा च योनिमुद्रां प्रदर्शयेत्। इति नीलसरस्वतीस्तोत्रं सम्पूर्णम्।